नमस्ते वार्ता संस्कृतं प्रति स्वागतम् इयमत्र नीतु आदौ प्रमुखवार्ताः ന്യൂസ് ഹെഡ്ലൈൻസ് ബ്രോട്ട് യു ബൈ ആർജി നല്ലെണ്ണ. ആർജിക്കാം നല്ലൊരു പ്രാർത്ഥനാശീലം. രമേശ് ആർജി നല്ലെണ്ണ. वर्षद्वयाभ्यन्तरे नक्सलिजं सम्पूर्णरीत्या परिवर्तयिष्यति इति अमितशाह महोदयेन प्रोक्तम्. एवं विकसनकार्येषु प्रधानमन्त्री महोदयायै 25 वर्षकार्यसूची भविष्यति इति केन्द्रगृहमन्त्रिणा भणितम्. कोर्बास्थानस्य निर्वाचनशोभायात्राया कार्यक्रमे भाषमाणः आसीदयम्. केरलराज्ये पुनरपि अतितापपूर्वसूचना प्रदत्ता. पालक्काड कोल्लम तृश्शूर जनपदेषु तापः इतोपि वर्धयिष्यति. विद्युत् उपयोगे अपि वर्धना जायते. विद्युच्छेदे श्वः निर्णयः स्वीकरिष्यति. केरलराज्ये नूतन वाहनचालन परीक्षा परिष्करणं श्वःतः भविष्यति. नूतन परिवर्तनोपरि वाहनचालन विद्यालय अधिकारैः प्रतिषेधमुन्नयन्ति. श्वःतः कर्मन्यासः भविष्यति. वार्ताः विस्तरेण. यूएई राष्ट्रे अद्य रात्रौ तः वृष्टिः भविष्यति इति पूर्वसूचना प्रदत्ता. आगामि शुक्रवासरपर्यन्तं राष्ट्रस्य सर्वेषु भागेषु वृष्टिः लप्स्यति इति संसूचयति. परन्तु जनैः आशङ्का मास्तु इति वातावरणनिरीक्षणकेन्द्रेण पूर्वसूचना ख्यापिता. प्रगतदिने रात्रौ तथा यूएई राष्ट्रीयस्य विभिन्नभागेषु वृष्टिः भविष्यति इति वातावरणनिरीक्षणकेन्द्रेण सूचितम्. राष्ट्रस्य पश्चिममेखलायां वृष्टिः आरब्धा. भागेषु वृष्टिः साकं प्रचण्डवाताः अपि भविष्यति. चण्डवातेन साकं मेघगर्जनमपि भवितुं साध्यता अस्ति इति अधिकारिणः उक्तवन्तः. समयस्मिन् आपत्काल प्रत्याहार प्राधिकरणेन पूर्वप्रतिविधान सज्जीकरणानि कृतवन्तः. अस्मिन् मासे भवित महावृष्टिः इतोपि भवितुं न अर्हता तथा आशंका अस्तु इति वातावरणनिरीक्षणकेन्द्रेण सूचितम्. वृष्टिः भविष्यति इति हेतुना गुरु अवसरे तथा शुक्र अवसरे दुबाई राज्यस्य प्रगतविद्यालयेषु अन्तर्जाल सुविधा द्वारा पठनं सज्जीकृतवन्तः. जनैः सुरक्षामार्गनिर्देशानि पालनीयानि इति आभ्यन्तरमन्त्रालयेन व्यक्तिगतम्. वार्तादलं जनम्. वर्षद्वयाभ्यन्तरे नक्सलिजं सम्पूर्णरीत्या परिवर्तयिष्यति इति अमितशाह महोदयेन प्रोक्तम्. एवं विकसनकार्येषु प्रधानमन्त्री महोदयायै 25 वर्षकार्यसूची भविष्यति इति केन्द्रगृहमन्त्रिणा भणितम्. कोर्बास्थानस्य निर्वाचनशोभायात्रा कार्यक्रमे भाषमाणः आसीदयम्. छत्तीसगढ़ छूट गया था क्योंकि यहाँ भूपेश कक्का की सरकार थी, मगर मैं कह कर जाता हूं मोदी जी को तीसरी बार प्रधानमंत्री बनाओ. 2 साल में नक्सलवाद को मूल समेत उखाड़ कर हम फेंक दें. मोदी जी ने कॉफी पिलाकर मुफ्त में कोरोना का टीका लगाकर देश को कोरोना से सुरक्षित करने का काम नरेंद्र मोदी जी ने किया है. भाइयों बहनों, नरेंद्र. और राहुल बाबा उस वक्त भी कहते थे ये मोदी टीका है मत लगाइयो, ये तो अच्छा है. कोरबा वालों, आप लोग उनका सुनते नहीं हो. आपने टीका लगा दिया, कोई उनकी सुनता नहीं. देश बनने लगा. फिर एक दिन परेशान होकर वो भी रात को बहना को लेकर अंधेरे में टीका लगाए. अरे राहुल बाबा, शर्म करो, शर्म करो. कोरोना जैसी महामारी में भी राजनीति करते हो. छत्तीसगढ़ राज्ये 10 मावोइस्ट भीकरान् भारतसेनया मारितवन्तः. प्रगत 24 होराभ्यन्तरे प्रवृत्त भीकराक्रमणे एव भीकरोपरि भारतसेनया आक्रमणं प्रवृत्तम्. एतैः सकाशं नैके शस्त्राणि अपि गृहीतवन्तः. पूर्वोत्तर दहल्यां भाजपा दल प्रत्याशी मनोज तिवारी नामनिर्देशपत्रिकां समर्पितवत्. एतस्य पूर्वं राजमार्गे प्रवृत्त शोभायात्रायां केन्द्र प्रतिरक्षणमन्त्री राजनाथ सिंह अपि भागं स्वीकृतवान्.
ऐतिहासिकप्राप्ताय भवति एप्रिल् मासस्य GST आयः 2.10 लक्षकोटिरूप्यकाणि इति 12.4% अभिलेखवृद्धिः एव सूचयति। अभिलोकप्राप्तं स्वैधीकृत्वा भारतस्य GST धनोत्पत्तिः 2.4% एव GST अभियोगे वृद्धिम् अभवत्। धनमन्त्रालय विभागेन नूतनगणना प्रकाशयति। 24-2000 वर्षे एप्रिल् मासे 2.10 लक्षकोटिरूप्यकाणि भवति GST आयः। प्रतिदिनं विना जाता धनोत्पत्तिः अपि 7.13% वर्धना जाता। एप्रिल् मासे केन्द्रविभागस्य GST 48,800 सहस्रकोटिरूप्यकाणि तथा केरलराज्यस्य GST 38,500 कोटिरूप्यकाणि अपि लब्धा। संयोजित GST आयः 99,000 भवति। अतितापेन उत्तरकेरळम् आगामिदिनेषु उष्णतरङ्गः अनुवर्तते इति केन्द्रवातावरण निरीक्षणकेन्द्रेण पूर्वसूचना प्रदत्ता। केरलराज्ये अतितापः पालक्काड जनपदे भवति। अत्र केसरजाग्रता सूचना परिवर्तयति परन्तु पीतजाग्रता सूचना अनुवर्तते। मासेऽस्मिन् अतितापः 1.40 तापमात्रा भवितुं साध्यता अस्ति इति सूचना। तृश्शिवपेरूर् प्रदत्ता जनपदे 39 तापमात्रा भवति। कोळिकोड जनपदे 38 तथा कण्णूर कासरगोड मलप्पुरम जनपदेषु 37 तापमात्रा वर्धिता भविष्यति। वयनाड जनपदे अपि 38 तापमात्रा भवितुम् अर्हति। ग्रीष्मकाल रोगाः अपि प्रसरणानि ज्वराः कामलारोगाः वसूरि इत्यादि रोगबाधितानुसारम् अभिवर्तना जाता। चौरसमुद्र प्रतिभासहेतूना तटप्रदेशे जाग्रता निर्देशाः प्रदत्ताः। वार्तादलं जनम्। किञ्चित् समयानन्तरं द्रौपदी मुर्मु रामक्षेत्रे भविष्यति। वार्तांशान् प्रति। अमेरिका राष्ट्रस्य पौरः भारतराष्ट्राय जय श्रीराम आहूतवान्। एतद्विषयः विभिन्नमाध्यमेषु श्रद्धामार्जयन्ति। US स्थाने पालस्तीन जिहादयः भारतोपरि मुद्रावाक्यम् आहूतवन्तः। तत्समये एव एतेन जय श्रीराम आहूतवान्। जय श्रीराम जय श्रीराम जय श्रीराम जय श्रीराम। छात्रवृत्तिपरीक्षायां विजयशतमानं न्यूनातिन्यूनं भवति। सर्वकारेण छात्रवृत्तिरूप्यकाणि छात्रेभ्यः न प्रदत्तम्। आर्थिकप्रतिसन्ध्यामेव धनवितरणं न कृतम्। पञ्चवर्षाय भवति छात्रावृत्ति ऋणशेषः सर्वकारेण न प्रदत्तम्। आर्थिकप्रतिसन्धि उन्नीयम् एव वितरणं न करिष्यति आक्षेपम् उन्नीतवन्तः। परन्तु USS छात्रावृत्ति ग्रहीतुं 70% अङ्काः आवश्यकम्। तावत् अङ्काः नो चेत् पराजयं भवति इति परीक्षाभवन् अधिकृतायाः उक्तवन्तः। समयेऽस्मिन् चतुर्कक्षा लिखित LSS छात्रावृत्ति परीक्षायां विजयं 20.8% इति अप्राप्तम्। भूतपूर्ववर्षे 17.3% अभवत्। LSS छात्रावृत्ति प्रश्नानुबन्ध छात्रेभ्यः सप्तकक्षापर्यन्तं प्रतिवर्षं 1000 रूप्यकाणि प्रदत्तवन्तः। USS छात्रावृत्तिं प्राप्नुवन्तः छात्रेभ्यः दशमवर्षपर्यन्तं प्रतिवर्षं 500-1,000 कोटि रूप्यकाणि लप्स्यते। परन्तु पञ्चवर्षाय एतत् रूप्यकाणि छात्रेभ्यः न लभ्यमिति आक्षेपम् उन्नीतवन्तः। 1,00,000 छात्रेभ्यः छात्रावृत्ति विभागे 37 कोटि रूप्यकाणि सर्वकारेण प्रदाव्यम्। वार्तादलं जनम्। केरलराज्ये इतोपि विद्युत् मूल्यः वर्धितुं सज्जा भविष्यति इति सूचना प्राप्ता। समयेऽस्मिन् प्रकृतदिने अपि विद्युत् उपयोगः 13,100.6 दशलक्षं घटकम् अवाप्तम्।
केरलराज्ये अप्रख्यापितविद्युच्छेद विना विद्युन्मूल्याः वर्धयिष्यति इति सर्वकारेण निर्णयः स्वीकरोत्। प्रगत नवम्बर् मासे सज्जीकृतविद्युन्मूल्यस्य मात्रा जून् मासे समापयिष्यति। एतद् विना विद्युच्छेदमपि भवितुं साध्यता अस्ति। सम्प्रदां विद्युच्छेदं कर्तुमपि चेत् विद्युत् प्रतिसन्धि परिहर्तुं शक्यते इति KCB संस्थायै सर्वकारं प्रति प्रोक्तम्। समयेऽस्मिन् केरलराज्ये प्रगतदिने अपि विद्युक्तः उपयोगः 10,100,00,000 ഘടകം अवाप्तम्। വാർത്താതളം ജനം തിരുവനന്തപുരസ്ഥ RCC കിരൺ സ്ഫുരണ ചികിത്സാ തന്ത്രാംശे विदेश भञ्जक आक्रमणं प्रवृत्तम्। 20 ലക്ഷം रुग्णानां स्वास्थ्यविवरणानि एव भञ्जकं करोति। आरक्षकविभागेन अभियोगः पञ्जीकृतः। തിരുവനന്തപുരസ്ഥ RCC ആതുരാലയെ നൈകെ ऋणानां शस्त्रक्रिया विवरणानि तथा रश्मि विक्रयण निधानफलानि अपि संरक्षणं कृतवन्तः। सञ्चिका विदारकमपि प्रगतदिने आक्रमणं कृतवन्तः। ऋणानां चिकित्सा सुविधा तथा संशोधनकार्याणि अपि परिवर्तनं करिष्यति वा इति संशयमस्ति। तन्त्रांशः परिहृत्वा चेत् ऋणेभ्यः दोषपूर्णरश्मि वितरणं प्रदास्यन्ति। एतद् ऋणानां जीवहानि अपि सम्भविष्यन्ति। प्रतिदिनं 500 ऋणाः एकरश्मि विकिरणं कुर्वन्ति। वार्तादलं जനം वार्ता संस्कृतम् अत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनntv.com सन्दर्शितां शुभं भूयात्।